त्र्यम्बके गौरी नारायणी नमोस्तुते या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः आदिदेवा नर्मदा देवीं ध्यानम् पुण्याकनिकले गंगा कुरुक्षेत्रे सरस्वती ग्रामे वायति वारण्ये पुण्या सर्वस्य नर्मदा श्रीवेसारस्वतम् पुण्यम् सप्ताहेन तुयामुनम् सात्या पुनाति गङ्गेयम् दर्शनादेव नर्मदा माँ नर्मदा की स्तुति। ओम नमः पुण्यजले आर्ते नमः सागर रामणे नमोस्तुते ऋषिगणे शंकर देहणे सते नमोस्तुते धर्मव्रते वरानने नमोस्तुते देवघरे कवन्दिते नमोस्तुते सर्वपवित्रपावने नमोस्तुते सर्वजगत् सुपूज्यते इति श्रीमद्